श्री स्वामी समर्थ जय जय स्वामी समर्थ यळकोट यळकोट जय मल्हार श्री मल्हारी मार्तंडाचा अतिशय प्रभावी असा हा सत्ते मंत्र सत्तेचाळीस वर्णांचा मंत्र खंडोबा नवरात्रीत तसंच दर रविवारी पठन करा ओम ह्री भ्रू तृं स्त्रुं ध्रुं ध्रू प्रियणानंद म्हाळसाभ्यां संहिताय श्रीमार्तंडभैरव रूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्तृं भ्रूं ह्रीं ॐ ह्रीं भ्रुं तृं स्तृं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं ्रुं भ्रुं तृं स्तृं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं तृं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः ्युं ध्रुं रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्री श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं तृं स्तृं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं तृं स्तृं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं तृं स्तृं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं तृं स्तृं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं ह्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं ह्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्तृं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रूं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ्रीं ॐ ह्रीं भ्रूं तृं स्तृं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं ह्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारे नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारे नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्तृं भ्रूं ह्रीं ॐ ह्रीं भ्रूं तृं स्तृं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं ्रुं भ्रुं तृं स्तृं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं तृं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रूं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं स्त्रुं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारे नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रूं तृं स्तृं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं तृं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं तृं स्तृं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं स्तृं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ ह्रीं ्रं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रुं त्रुं स्त्रुं ह्रुं ध्रुं प्रियणानन्द गङ्गामाळसाभ्यां संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं ह्रुं स्त्रुं भ्रूं ह्रीं ॐ ह्रीं भ्रूं त्रुं स्त्रुं ह्रूं ध्रुं प्रियणानन्दगङ्गामाळसाभ्यां <attan> संहिताय श्रीमार्तण्डभैरवरूपाय श्रीमल्लारये नमः भ्युं ध्रुं रुं स्त्रुं भ्रुं ह्रीं ॐ